भूतानि सदृष्ट्वा मृडयातिनः नमोऽस्तनीलग्रीवाय सहस्राक्षाय नीडुषे अधोजेयस्य सत्त्वानोहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्मपयोरात्रियोज्जां यासदेकशेषमपरः गोष्ठाय कृक्षाय च नमः सल्प्याय गेक्षाय च नमः काट्याय क्वरेष्ठाय च नमो आहृदयाय च निवेशयाय च नमः पागुंसव्याय च रजस्याय च नमः शुष्काय च हृत्याय च नमः लोप्याय च लप्याय च नमः ऊर्म्याय च शूर्म्याय च नमः पन्नाय च पन्नसज्जाय च नमः उपकर्माणाय च विघ्नते देवगं रुद्रोपस्थिताः ये वृक्षे सस्पेञ्जरः नीलग्रीवा विलोकिताः ये भूतानामधिपतयो विसिकासकवर्धिनः ये अन्येषु विद्यन्ते पात्रप्रतो जनान् ये पदाम्पदरक्षय अयिलप्रदायुधः ये तीर्थानि प्रचरन्तः शुगावन्तोरुषङ्गणः य एतावन्तस्य पूजाकुंसस्य यशो रुद्रावितस्तरे तेषाकुं सहस्रयो जने वदन्वानधर्मसे नमो रुद्रेभ्यो ये पृथिव्यां येन्द्रक्षये दिव्येष मन्नं वातो वर्षमिषभस्तेभ्यो दशप्राजिपुयि दशप्रदशेभ्यो नमस्ते न प्रणीत तेयं दुष्मस्तनोतिष्ठितं भोजं वेदामि त्र्यम्बकमयामहे सुगन्धं पुष्टिवर्धनं मुबारक वन्दनान् मुच्चोतां यज्ञस्य मायहस्रभानवेजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरुद्रुमा विशान्तकः तेनान्नेन आप्यायस्व नमो रुद्राय विष्णवे मुत्युर्मे पाहि ओम शांति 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 अग्नाविश्वाजे भरागतौ वाजस्तमे प्रथमस्तमे प्रैतिस्तमे धेतिस्तमे कृतस्तमे सुरस्तमे श्लोकस्तमे श्रावस्तमे श्रुतिस्तमे ज्योतिस्तमे सुवस्तमे प्राणस्तमे पानः चमे व्यानस्तमे सुस्तमे चित्तञ्चमाधीतञ्चमे वाक्चमे मनस्तमे चक्षुस्तमे श्रोत्रञ्चमे दक्षस्तमे बलञ्चम ओजस्तमे सहस्तमे आयुस्तमे जराचम आत्मा च मे तनुश्च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगच्छ मेधनञ्च मे वसश्च मे धिषश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे व्युत्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यश्च मे सुखञ्च मे सुपदञ्च मे वृद्धञ्च मरुद्धिश्च मे क्लप्तञ्च मे क्लप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वसश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतश्च मे विश्वञ्च मे महश्च मे संविश्च मे ज्ञात्रञ्च मे सुश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मे ऋतञ्च मे मृतञ्च मे अक्ष्मञ्च मे नामयश्च मे जीवातश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे सुखञ्च मे स्थैर्यश्च मे तश्च मयेमश्च मे इतिश्च मे गतिश्च मे अग्निश्च मयेन्द्रश्च मे सोमश्च मयेन्द्रश्च मयेन्द्रश्च मे अन्तरिक्षञ्च मयेन्द्रश्च मे ज्योतिश्च मयेन्द्रश्च मे यश्च मयेन्द्रश्च मे मोक्षाश्च मयेन्द्रश्च मे प्रजापतिश्च मयेन्द्रश्च मे अगमश्च मे अल्पश्च मे दाभ्यश्च मे विविच्च मे उपागमश्च मे प्रज्ञावश्च मे द्रावणश्च मे आसनश्च मे प्रतिप्रस्थानश्च मे लग्नश्च मे यज्ञश्च मे वर्गश्च मे वेदश्च मे दृष्टियाश्च मे चमसश्च मे ग्रावाणश्च मे